श्रीरामचंद्र परब्रह्मणे नमः स्वाहा। ओम श्रीं श्रीरामचंद्र परब्रह्मणे नमः स्वाहा। ओम श्रीं सीताय नमः स्वाहा। ओम लम लक्ष्मणाय नमः स्वाहा। ओम बम भरताय नमः स्वाहा। ओम सम शत्रुघ्नाय नमः स्वाहा। ओम ह्रीं हरिमर्कटमर्कटाय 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 स्वाहा। ओम त्रीं त्रीं ओम ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे सप्तमः सर्गः प्रारम्भः। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम सर्वकार्याणि शीघ्रं साधय साधय स्व। सा भीष्मजालं बलवान् ददर्श वासक्ति वीडियो निस्वंगजालं यथा प्रवृत्तिमुषे मेघजालं युज्युत्प्रियन्तं सविंगजालं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। निवेशनाः विविधाश्चलाः प्रधानशङ्कादिजपशालाः मनोहराश्च पुनर्विशालाः ददर्शवेस्मादृश्यन्द्रशालाः स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स्वाहा। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम गृहाणि नानावसुराजितानि देवासुरैश्चापि सर्वेषु दोषे परिवार्जितानि कविदतरसा स्वबलार्जितानि स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम तानि प्रयत्नाभिसमाहितानि मयैव साक्षात् विवृणुतानि महीतले सर्वगुणोत्तराणि तदलङ्काधिपते गृहाणि स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम ततो ददर्शोचितमेकरूपं मनोहरं काञ्चनरूपरूपं रक्षोत्तमस्यात् फलानुरूपं गृहोत्तमं यपद्रूपरूपं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। महीतले सर्गमिव प्रकीर्णं श्रिया जलन्तं मुहूर्तनकीर्णं नाना तरुणाङ्कुसुमावकीर्णं गिरेरिवाग्रं राजसावकर्णं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। नरी प्रवृत्तेरिव दीप्यमानं तटिद्वम्बोदर्च्यमानं हंसप्रवृत्तेरिव हव्यमानं सियाकितुं के सुकृता विमानं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः सर्वकार्याणि शीघ्रं साधय साधय स्व। यदा नाग्रं उदातचित्रं यदा नमश्चक्राचन्द्रचित्रं यदर्शुक्तीकृत ददर्शुक्तीकृतमेकचित्रं विमानरत्नं मुहूर्तचित्रं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। महीकृता पर्वतराजपूर्णा शैला कृता पुष्पवितानपूर्णाः वृक्षा कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। कृतानि भेस्पाण्ड्यपाण्डराणि तथा पुष्पाण्ड्यपुष्कराणि पुनश्च पद्मानि सखेस्राणि धन्यानि चित्राणि तथा वराणि स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। ओम पुष्पोक्तयं नाम विराजमानं रत्नप्रभावच्यवर्धमानं युष्पोत्थमानं उपजोत्थमानं महाकवितुत्र महाविमानं स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। कृताः वैडूर्यमया विहङ्गाः रूप्या प्रबालचित्रा विहङ्गाः चित्रार्चनाः भुजगाभुजङ्गाः जात्यानुरूपाः स्वर्गाः शुभाङ्गाः स्व। ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डाय विचेरिं स। ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व। प्रबालजिम्मूढजिम्मभट्टाः सलीलमावार्जिम्मभट्टाः कामस्य साक्षादिबान्धुभट्टाः कृता विहङ्गाः सुमुखाः सुभट्टाः स्व। ओम आगच्चागच्चायं ह्रीं क्लीं
चामुंडा ये विचेरिम स ओम ऐं आं ह्रां ह्रीं ह्रूं रः आस् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वान् युज्यमानस्य गजसहस्ताः सखेस्वरा पद्मलपत्रहस्ताः बभूदेवी च कृतसहस्ताः लक्ष्मी दिवापद्महस्ताः स्व ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचेरिम स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओमिदेव तद्गृहापि सोम सोम नमः समेस्मयोनागमिचारु खुशोपनम पुनश्च तत्परभसुगन्धसुगन्धरिमिव चारुगन्धरं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा हिविचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स ततस्यतां कापि अभिवच्य भूषितां चरणपुरीं दशमुखबाहु बालतां दृश्यतां जनकसुतां सुभूषितां वत्सुदुःखिताः पतिगुणवेगनिश्चितां स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा हिविचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ततता बहुविधबाहुतात्मनः कृतात्मनो जनकसुतां सुवर्तनः अपस्थितो दुःखदुम्मनः सुचेक्षः अपरवर्तितो महात्मनः स्वामिच्चरिषे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे अष्टमस्वर्गप्रारम्भः ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ततः सा तस्य मध्ये भवनस्य संस्कृतं महद्विमानं मणिवज्रतिर्जितमृतजिमोनदा जालकुत्रिमं ददर्श वीरः भवनात्मजकविः स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम ताप्रमेयो प्रतिकारकृतिमं कृतं स्वयं साधितस्करणा दिवङ्गतं वायु प्रतिष्ठितं यदराजदादिश्च पदस्य लट्महत्तु स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व न तत्र किञ्चिन्न गुरुरत्नं रहितो न तत्र किञ्चिन् महारत्नोत्तो न ते विशेषा नैता सुरेष्टुवे न तत्र किञ्चिन् महाविशेषवत्तो स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तपस्समाधान पराक्रमार्जितं मनस्समाधान विचारचरणम् अनेक संस्थान विशेषनिर्तं ततत्तुल्यदृशा विशेषदर्शनं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स मनस्समाधाय शीघ्रगामनं तराकुलं मारुतुल्यगामनं पूर्णात्मना पुण्यकृता महात्मना यशस्वनामग्रविदां विवालयं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व विशेषमालं विशेषसंस्कृतं विचित्रकुटुम्बकुटमण्डितं मनोभावं शरदन्द्रनुलं विचित्रकुटुं शिखरं गिरेर्यथा स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व वहन्ति यं कुण्डलशोभितारणाः महासनामपचरा निशाचराः विवृत्त विध्वस्त विशाललोचनाः महाजवाभूतगणाः सहस्रशः स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व वसंत पुष्पोत्परा चारुदर्शनं वसन्तभासादिवकान् दर्शनं सा पुष्पकं तत्र विमानमुत्रं ददर्श वानरवीरसतमः स्व ओमिच्चरिषे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे नवमस्वर्गप्रारम्भः ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व दश्चालय वरिष्ठश्चावधे विप्लवायुधं ददर्श भवनं षष्ठं हनुमान् महर्तात्मज स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम अर्थयोजनविस्तीर्णम् आयुधं भोजनं महत्त्व भवनं राष्ट्रेन्द्रश्च बहुप्रसादसङ्कुलं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओमार्गमाणस्वैदिः सीतायुतलोचनं सरदपर्चक्रमानुमान हरसूदनः स्व ओम आगच्छ ह्रीं क्लीं चामुण्डा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सह गव्रः मम सर्वकार्याणि
शीघ्रं साधय साधय स्व उत्तमं राक्षावसम हनुमान अवलोक्यन्न आसादलक्ष्मण राक्षेन्द्र निवेशनं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्वां चतुर्विषाणैः विधैः त्रिविषाणैः तदैव च परीक्षितु समादं रक्षमाणं वदायुधैः स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्व ओम राक्षसाविच्यपत्निमे रावणस्य निवेशनं मुहूर्ताविच्य विक्रम्या रजकन्या विरावृतं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम तन्नक्रमकराकिनं तिमिङ्गलशाकुलं वायु वेगसमुद्दुतुम्मन्नगेरीं सागरं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्व ओम या हि वैश्रणी लक्ष्मी या चान्द्रे रिवाहिनी सा रावणगृहे सर्वाणि मे वारवाहिनी स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्वं या च राज्ञः कुबेरश्च यमश्च वरुणश्च वा तादृशी तद्विशिष्टा वा बुद्धिरचिगृहेष्व स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम तस्य अर्ण्यस्य वेश्यस्य वेश्य चान्यत सुनिर्मितं मोहनिर्याः संकीर्णं तदर्शभवनात्मजस्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ब्रह्मणे अर्थे कृतं दिव्यदिव्यस्कर्मणा विमानमुष्टमुन्नामासुरर्तिमूर्छितं स ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्व परेण तपसा लभेत् कुबेरः पितामहत्व कुबेरमोजसा जित्वा लभेत् तत्राट्येश्वरः स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्राहमं सर्वकार्याणि शीघ्रं साधय साधय स्वामिहामुग्रसमायुक्ते कार्तस्वरेणमये सुकृतैः राजितं सम्भयैः प्रदीप्तिभविष्य श्रिया स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वामिर्मन्त्रसङ्काशैः उल्लिखद्रुवामरं कोटाकारे शुभाकारे सर्वदसबलं कृतं स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम ज्वलनार्घप्रतिकासं सुकृतं विश्वकर्मणा व्योमसोपानसंयुक्तं चारु प्रवर्वेदिकं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा जालपातहीने रिक्ते काञ्जने स्फाटिकेन बीजेन्द्रलील महाविनामणि प्रवर्वेदिकं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विद्रुमेण विचित्रेण मणिभिश्च महादने स्तुलिस्थलाभिश्च वक्ताभिः सलेन विराजितं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम चन्दनेन च रक्तेन तापनय्यनिभिरेण च स्वपञ्चगन्धानि युक्तम् आदित्य तरुणोपमः स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व कोटाकारे वराकारे विविधैः सबलं कृतं विमानं पुष्पं दिव्या आरोहमाकवे स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तत्र तत्सा तदा गन्धं मानवृक्षाणं समूह दिव्यं समोचितं शीघ्रं रूपवन्तं विमानलं स्व ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम सागन्धत्वं महासत्वं बन्धुबन्धुभूतम् इति एव युवाचिव तत्र यत्र स रावणः स ओम आगच्छागच्छामि ह्रीं क्लीं
चामुंडा ये विचेरिम स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व ओम रावणस्य वनकान्ता कान्तां वरस्त्रीं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वामणि सोपानं कृतां हेमशाल विभूषितां स्वाड्गे रौतलां दन्तां तरद्रुभगां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व मुक्ताभिश्च रोपजामि करैरपि भूषितां संवैः सुबाहु सम्भूषितां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय समये रुच्य विरुच्यैः समन्तात् सुभूषितैः समये पच्चिर्वाच्यैः दिवं संहृस्तां विभस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा महत्या कृतियास्तीर्णां पृथ्वी लक्षणां क्रिया पृथ्वी विस्तीर्णं सराजगृहमालिनीं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व नादितामत विहागैः दिव्यगन्धाद् परार्ज्य सुवर्णोपितां रक्षोदु निषेवितां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व धूम्रं अगुरुतुबेना विमलां सवानरां चित्रां पुष्पभारिणा कल्माषीमिव सुप्रभां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व अमरसम्मलादिरणीं मृत्यामृसादिनीं पां शोकनाश्रीं दिव्याश्रीजननीं विवस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व इन्द्रियान्द्रियार्थासु पञ्चपञ्चावृत्तमये तर्पयामास तदा तदा रवणपालतः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व स्वर्गोऽयं देवलोकोऽयं दृश्येयं पुरी भवेत् सिद्धर्हेयं राहिश्च इति मन्यित्वा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व पराज्यति वा पश्चात् प्रदीप्तान् तत्र काञ्चनान् धूर्तान् विवाहतुरैः देवनेन पराजितान् स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वं दीपानां च प्रकाशेनादेशा रावणश्च अच्चर्भिः पूष्णानं च प्रदीप्ते तुभ्यमन्यते स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व ततो अपश्यत् कदाचिनं नानावर्णाम्बरस्त्रिजं सहस्रं वर्णारिणा सा नानावेशभूषितं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व अमरवृत्त्यर्धरात्रिदो पाननिद्रवसङ्गतं क्रीडत्वमृतं रात्रो पराभरणभूषितं स्व ओम आगच्छागच्छ किरीटत्वमृतं रात्रो सा बलवत्तदा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व निःशब्द हम सब्र तत्र सुप्तं विरुध्ये निःशब्दान्तरभुष्टं निःशब्दां च ब्रह्मणं यदा पुनः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम तासां समृद्धन्तानि मीलिताक्षणमारुति अपश्यन् बुद्धवन्तानि वदनान् स्योच्चतां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वं प्रबुद्धानि बुद्धानि तासामुत्वाक्षपा चे पुनः समृद्धमन्त्राणि रात्रावुः सदा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रिं हीस् कव्रिं हूस् कव्रिं हूस् कव्रिं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वमुखानि इमानि मुखपद्मानि नीतिमतषट्पदाः आमोजानि विपुलानि प्रार्थयन्ति पुरःपरः स्व ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडा हे विचेरिम स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम इति चामुण्डिति श्रीमान् उपत्वामः के मेने गणस्थानी समान सुरलोत्वयि स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुंडायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सा तस्य सुबेलसाला ताभिः श्री विराजदासारथि प्रसन्नाद्योः तारावे अभिसो अभिधाः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुंडायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सचदाभिः प्रवृतः सुषुभे रक्षादिभा यदा योडपति श्रीमान् ताराभिः समृतः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम इच्छिते भ्रातारः पुण्यसेठ समावृताय मत्सासंगधे कृष्णाय दिवेनेरि सदा स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम ताराणामिव सुयुक्तं मातानां महतीनां शुभाढ्यां प्रभावरणस्वरासादिचो विरेजो तत्रयोषधां स ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व यावृत्तगुरुभिर्निष्क्रा प्रकीर्ण वनभूषणाः पानाव्यायामकैलेषूणत्रे विचेतनः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व व्यावृत्ततिलकाः केचित् केचित् तन्तुरूपराः पार्श्वे गणधारश्च काचित् परमयोषधः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व मुक्तार और्तः उत्तार और्तश्चान्याः काचित् स्रवसः व्यावृतस्नातमः किशोरिवाहितः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व सकुण्डलधराश्चान्याः विच्छिन्नमूर्धितसृजः गजेन्द्रमूर्धितः पुलतः लतायु महावने स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व यन्त्रांशो किरणाभास्य आराः कासाञ्चिदत्कुडाः हंसा इव सुप्ताः सर्वज्ञेष्योषधां स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व परसां च वैडूर्याः कदम्बायुभक्षणाः यमसूत्राणि जान्याका चक्रवाकाय वा भवन् स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय सांसकारणवाकिर्णः चक्रवकोपकुचिताः अपगायुवतारेजोः यङ्ग्नेः पुल्लेरिभस्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व किङ्किणीजालसङ्कसः सा हैम विपुलाम्बुजाः भावक्रियसस्थिराः सुप्तानध्यायिवा भुवस्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व बुरदश्वङ्गे सुखासाञ्चिक चाग्रेष्ठं स्तः बहवो भूषणानि वा सुवा भूषणराजे स्व ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सुखां साञ्च महाकाशाञ्चे मुखमारुतिकम्बिताः उपरि वक्त्राणां यादुयन्ते पुनः पुनः स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ताः पताका युवतुताः पत्नीनां रुचिरप्रवाह नानावर्णसुवर्णेषु वक्त्रमालेषु रेजरे स्व ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व अवल्गतत्रिलासाञ्चित् कुण्डलानुसुभाक्षां मुखमानसम्भ्रामदमन्दस्योषधां स्व ओम एव आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व शर्करा सुगन्धश्च प्रकृत्या सुरभिः सकः तासामुदनिस्त्वे सह शिशे विरावणं तथा स्व
ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वां रावणान् संघाच काचित् रावणयोषधा मुखान् सपत्नीनाम उपाच किरण पुनः पुनः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः सर्वकार्याणि शीघ्रं साधय स्वामित्यर्थं सिद्धमनसो रावणेतावर स्त्रियः अश्वतन्त्रा सपत्नीनां प्रियामेवाचरं तथा स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स बहून् भुविधान्याः परिहारि विभूषितान् हंसुकान् चिरम्याणि पर्वता तत्र शिरे स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व मन्यावक्षास्यन्यासः तस्याः काचित् पुनर्भुजम् अपरात्मङ्गमन्यासः तस्याच्चापि पुरोभुजो स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स उरूपार्चकडियुष्टा अन्योन्य समाश्रिताः परस्परनिष्ठङ्ग्योपनिस्त्रेवसानघः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स अन्योन्यपुसूत्रिणा श्रीमाला कृता सा मालैव कृता सुते सुतमे मत शतदा स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स लतानां अधमे मासे फलानां वायुसेवनात् अन्योन्यमालाकृतं संसक्तुसोमचें स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व यदि व्येष्टित सत्कन्यम् अन्योन्यपराकुलम् आसीत् जन्मभूतं श्रीवनं रावणस्य दत्त्वा स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व उच्चिदेषु विक्तं नाथासां योषितां तथा विवेकसख्याधूतं पुष्णाङ्गाम्बरस्त्रजं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व रोवणे शोकसंविष्टेताः स्त्रियो विधप्रभाः ज्वलन्तः काञ्चन्याः दीप्ताः परेषां तान् विशाय स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व राजऋषिपितृदैत्यानां गन्धर्वाणां ज्योतिषधः राक्षसानां च याः कन्याः तस्य कामसंगताः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स युद्धकामेन तु सर्वा रावणाः वृताः श्रियः समधा मुद्राणि वा मोहिताः किचिदागताः स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स न तत्र कञ्चित् प्रमुदा प्रसज्य वीर्योपगणेन गुणालब्ध्या न चान्य कामाभिजन्न च पुरार्वा न विनार्वा जनकात्मजां तां स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व ओम न चाप्गुणेन न जेन रूपा न दक्षिणा न रूपचारिता भार्यावतस्य न हीन सत्त्वा न चापि कान्तस्य न कमनीया स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स बहुबुद्धिशरीश्वरस्य यादिदुषीरागधर्मपत्नीमायुधा राक्षसराजवर्याः सुजातमस्येः साधुबुद्धेः स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स पुनश्च चो चिन्तयतोर्ध्रुवो ध्रुवं वसिष्ठो गुणतोषिताद्राधाय पश्चां प्रथमान् महात्मालङ्के स्प्रकष्टमनारकरिमा स्व ओम इच्छरे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे दशम स्वर्ग प्रारंभ ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व तत्र दिव्योपमुख्यं स्वाडिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर सैनासनं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं सः ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व दान्तकाञ्चनविचित्राङ्गैः वैडूर्य चपरास्त्रे महार्वे शरणोपेतैः उपने महादनैः
स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा तस्य चेत् मे देशे दिव्यमाला विभूषितं ददर्श पौण्डरञ्जित्रं तारादे पतिसन्नभं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा जातुरुपरिचित्रं चित्रवान् शुभप्रभम् अशोकमालावित्तं सम्मतदर्श परमासनं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा बालविजनस्ताभे बीजमानं समन्तदा गन्धैः युधे दुष्टैः वरदूपेन धूपतं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा परमस्तरणास्तीर्णम् आविकाचन समृद्धं दामाभिवर्माल्यानां समन्ता उपवासितां स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सः ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा तस्मिन् जीवतु शङ्कासं परिदित्तोत्तमकुण्डलं लोहिताट् महाबहो महारजित वाससं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सः ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा लोहिते नाल्लिप्ताङ्गं चन्द्रेण सुगन्धना सञ्चारक्तेमिवाकाशं तोयिदं सतृढं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सः ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हेस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा उत्तमाभरणे दिव्यैः स्वरूपं कामरूपणं संवृक्ष वनगुल्माढ्यं प्रसिद्धं विवमन्दरं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सः ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हेस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा किरीटितुम्रतं रत्रो पराभरणभूषितं प्रियां राष्ट्रकन्यानां राष्ट्रीणां सुखावहं स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा पीत्वा पठितुं जभि ददर्श समहागवे वास्तुरे सेने वीरं प्रसुप्तं राष्ट्राधिपं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा निःश्वसन्तं यथा नगं रावणं मानहर्षमासाद्य प्रमोदग्नः सो अप्सर्पं सो भीतवत्तु स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सावधारोहणमासद्य वेदिकान्तरमासदा सुप्तं राक्षार्दूला प्रेक्षिते स्म सा महाकविः स्वा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वां सुस्वेरक्षेन्द्रस्य स्वपदसैनोत्तमं गन्धविस्तारसंविष्टेदा प्रसरणं महत्तु स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा काञ्चनाङ्गसन्नतो ददर्श सा महात्मनः प्रक्षिप्तो वृक्षन्द्रश्च मुजो वेन्द्रदयो मो स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा ऐरावत विषाणाग्रे आपीडेन कृतवर्णो वज्रलिखित वीणांसोष्णिजे कर्मरक्षतो स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा पिनो समसुजातंसो संगतो बलसंयुतो सलक्षणगङ्गस्थो सङ्ग्लीकृतलक्षतो स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा समृतो वर्गाकारो वृत्तो कर्करो विक्षुप्तो शैरे शुभ्रो पञ्चशेर शिवोर्गो स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा सुचितिकल्पेन सुशीतेन सुगन्धना चन्द्रेण पराध्यना सुरलिप्तसलङ्कृतो स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वा उत्तमस्त्रिमिदोत्तो गन्धोत्तम ऋषियुतो यक्षगन्धर गन्धर्वो देवदानवराविणो स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सां ददर्श कविस्तस्ता बहु सैनसंसुतो मन्दरः स्यान्तरे सुप्तो माहि ऋषिता इव स्वा ओम आगच्छागच्छायं
चाईं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वान्ताभ्यां सपर्पूर्णाभ्यां पूजाभ्यां रट्यस्पुरा सुस्वेशलशृङ्गासः शृङ्गाभ्यां मन्त्रः स्व ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वात्सुतपन्नागसुरभिः वकुलोत्तमसंहिता मुष्टान्नरसंगं संयुक्तः पानगन्धपुरस्सरः स्व ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सः ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वां तस्य राक्षसिंहस्य निचक्रामहामुखात् तुषयानस्य विनिःश्वासः पूरयन्निव तद्गृहं स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सः ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय सा मुक्तामणि विचित्रेण काञ्चनेन विराजितं मुक्ता मुकुटेन वृतेन कुण्डलो ज्वलिताननं सा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा रक्तचन्दनदिग्धेन तदा हारेण शोभना पीनायितवसालेन वक्षसा विराजितं स्व ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा पाण्डुरेण उपद्येन सोमेण चतियेक्षणं मोहार्वेण सुमितं वितेनोत्तमा सा स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा मेषराशिप्रतिकासं निःश्वसन्तुं भुजङ्गवित्तु गङ्गे महत्त्वयन्ते प्रसिद्धगुञ्जरं स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा चतुर्भिः काञ्चनीदीपैः दीप्यमानं चतुर्दशं प्रकाशकरसवाङ्गं वेगं विचित्रणैरिव स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा पादमूलगतश्चाभि ददर्शसु महात्मनः पत्नीश्च परिवारस्य तस्य रक्षपदे गृहे स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा शशिप्रकाशवदनाः चारुकुण्डलभूषिताः आम्लानमाल्याभरणाः तत्र सरयूतभः स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा नत्तवादुत्तकुशलः रक्षेन्द्रभुजाङ्गकः वरामरणधार्ण्यो निषण्णात् ददृशेर्हि स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा वज्रवैडूर्यगर्भाणि श्रवणान्तेषु षितां ददनसुतापर्याणि कुण्डलाङ्गदानि च स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा तासां चन्द्रोपयुक्तैः शुभैः ललितकुण्डलैः विराजमानं तदा नारावगणैरिव स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा मदव्यायां किन्नस्ता राक्षेन्द्रस्योषधः देषु देशवकाशेषु प्रसुप्ताः सुरमध्यमाः स्व ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय साङ्गाहारै तथा वाण्ये कोमले रक्तसालिनी विन्यस्सु सर्वाङ्गे प्रसुप्ता वरवर्णैः स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा काचित् विण्णां रक्षित्य प्रसुप्ता सम्प्रकाशदे महीनिधि प्रकिलिवा नलिनी पोतमाश्रिता स्वा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा अन्याकण्ठगतेनैव मण्डुकानाशिदेशना प्रसुप्ता भवनीवत्रे बालपुत्रे वत्सरा स्व ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः आस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा पणहं चारुसिर्वाङ्गे पीठ्यसिदे सुमस्तनि चिरश्चिररमणं लब्ध्वा वृषिज्यो भवनि स्वाहा ॐ आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ॐ ऐं आं ह्रां ह्रीं ह्रूं रः
नास कवरिम हीस कवरिम हूस कवरिम होस कवरिम सह कवराम सर्वकार्याणि शीघ्रं साधय साधय सा काचित् वंच परिषिद्या सुप्ता कमलोचना रहा परितमं गुर्या सा कामे च कामनि स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवराम सर्वकार्याणि शीघ्रं साधय साधय स्वा विपन्ये परिकुर्यान्या नीता रुक्तसाल नैरित्रावसवन प्रप्ता सा कान्ते भवनि स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा अन्याग्निसङ्कासे मधुपीने मनोरमे मृदाङ्गमर्विद्याङ्गे प्रसुप्तागमत्रोलोचना स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा भुजपार्श्वान्तरेण कक्षकेन कुशोदरी पणवेन सह विञ्जा सुप्ता मदकृतश्रमा स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा डीनिमं परिकुर्यान्या तदैव आसक्तिर्निमा परसुप्ताधरणमत्सा भोगुये वावनि स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा काचिदारणं पुनरे भुज संयोग पीडितां कृत्वागोत्त्राक्षे प्रसुप्तामतमोहिता स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा कलसे विविध्यान्या परिसुप्ता भादिवामनि वसन्ते प्रक्षुला बाले उपरमार्जिते स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा पाणिभ्यां च कुचो काचित् सुवर्णकलशो उपागुह्य बलासुप्ता निद्राबलपराजिता स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा अन्या कमलपत्राक्षे पूर्णेन्दु सुदुर्सारण अन्या मालं शुश्रुणि प्रसुप्तामद मदविफला स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा ओम मतो ज्ञाने विचित्राणि वरस्त्रियाणि पिट्यकुजोसुप्ताः कामुन्यकामुकानि वस्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा तेषाम् एकान्त विन्यासे सैनां सैनेषु मे तत्र सुपर्णाम् अपरां सकपि श्रीं स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा मुक्तामणि समायुक्तैः भूषणेषु भूषितां विभूषयन्ति तत्त्वश्रियो भवनोत्तमं स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा गौरीकनकवृन्दाभां निष्ठावन्तु परेस्त्रिङ्गपुण्डोत्तरीन्द्रत्रासायिनां चारुरूपिणीं स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा सतां पुष्टामः भो भूषिता मारुतात्मया तर्कयाम सुमतिधिवन संपदा तर्कयामास सीतिथि रूपयवन संपदा हर्षेण मतायुक्तो ननन्द हरियोद्भस्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा स्फोटयामास चुचोम्बुच्चुं ननंद जक्रीडे जगो जगावा संभो निराहो निपाद भूमो निदर्शयन् स्वां स्वकृतिं कवीनां स्वा ओमिच्चर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे एकादश सर्ग प्रारम्भः ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा अवधूये च तामुद्धे बभ्वा सदा जगाम चापरां चिन्तां सीतां प्रति महाकवि स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा न रामेण वियुक्ता सा सुप्ता मारुतभामिनी न भोक्तुं न अलङ्कार्तुं न पानमुपसेवितुं स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विच्चेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रहा हास कवरिम हीस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वा ओम नान्यं नरवासदं
सुराणामभिषेस्तुनं नहि नाम समाक्वच्यत् विद्यते त्रिदशेषु वै स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स अन्यै मितिरिचिच्च भूय तत्र जजार सः बाणभूमि हरिश्रेषा सीता दर्शनोत्सुकस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स क्रीडितेन प्राक्लान्तः गीतेन च तदापराः वृत्तेन च प्राक्लान्तः पानविप्रातः सदा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स मोरजेषु मदङ्गेषु पीठिकेषु संस्थिता तदा स्तरणमुख्येषु सविष्टा चापराश्रये स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स अङ्गनानि सहस्राणि भूषिणितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्थभाषणा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स अहं देशकालायुक्तेन युक्तवाक्याविधायिना रथापृसंस्तुतं ततः सरयोद्भस्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व अन्यत्रापि भरस्त्रीणां रूपसल्लापशालिनां सहस्रयुवतीनां तु प्रसुप्तं सा ततः सहस्रा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वां तासां मध्ये महाबोः सुषुभे राष्ट्रेश्वरः गोष्ठे महतिमुख्यानां गवामध्ये यदा वृषः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वां सा राष्ट्रेन्द्रः सुषुवेताभिः परिवृतस्वयं करेणापि रथाकिन्यो परिकीर्णो महात्म्युपस्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वां सर्वकामैरुपेतं च पानभूमि महात्मनः ददर्शर्शार्दूलः तस्य रक्षपते गृहे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स मृगाणां ईशानं च वराहणं च वागसः तत्र यस्तानि मांसानि पानभूमिं ददर्श स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व रूपेषु च विशालेषु भजनेऽर्थभक्षतां ददर्शर्शार्दूलः मयूरां कुक्कुटां ततः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स वराहमर्दश वराहर्दशकान् दधि समुच्चलायितान् शल्यान् भुगुभुरेण च हनुमान् नन्वैच्छदा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स किर्करान् विधान् चिद्धान् चकरो रथवक्षदान् महिषान् शल्यान् च जगान् च कृतिनिषदान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स लेव्यानि ज्योत्यानि वीयानि भाव्यानि भोज्यानि विविधानि च तथा आम्ललोणोपितं स्तैः विविधैर्रागषाढभैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स आरुणपर्केयूरैः नापविद्ये महादने पानभाजन विक्षिप्ते फलैश्च विधेयैर्भिः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स कृत्पुष्पोपहाः भू पुष्पोहारा भूहधिकमुषद श्रीं तत्र तत्र च विन्यसे सुष्टिस्त्रैः सेनाश्रैः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पानभूमिनामिनि परित्ये उपलक्ष्यते बहु प्रकार विधैः वर संस्कार संस्कृते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मांसैः कुशलसंयुक्ते पानभूमिकते पृथिक् दिव्याः प्रसन्नाविदाः सुराः कृतासुराभिः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वां शर्करा आस्य वाद्विकः पुष्पासव फलासवाः वासुसूर्णैः स्विदैः दुष्टैः स्तैः पृथक् पृथक् स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सन्तता स्वे भूमेः माल्ये शिवसंस्थे हिरण्मये शिवदेः वाजनेः स्फाटिकेरपि स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा जिम्बूर्णदमे चान्ये कारके अभिसंस्कृता राज्यतेषु कुम्भेषु जिम्बूर्णद मयेषु च स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा पानश्रेष्ठं तथा भूरि कपि तत्र ददर्शो अपश्यतु कुमारी शीतोमणिबीजानि च स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा राज्यतानि च पूर्णानि भाजनानि महाकविः कचिदन्नं सहस्राणि कचित् पानानि सर्वसः स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा कचिन्नैव प्रभीतानि पानानि स ददर्शः कचित् भाक्षान्ति विधानि कचित् पानानि भागसः कचिदन्नवशेषाणि वचन् वैविचारः स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा कचित् सम्पन्नैः कारकैः कचित् गालोलतैः कृतैः कचित् समृद्धफलानि जलानि च फलानि च स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सेनान्यत्र नारिणे शुभ्राणि भूतापनः परस्परं समाच्च कचित् तवराङ्गनः स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा कचित् वस्त्रमान्यान्याः स्वपाञ्चा वरदायि च हूर्ता जबलासुता निद्राबलपराजिता स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तासामुच्चासहस्रेण वस्त्रमाल्यन्ति गात्रं नात्यर्थं स्पन्दे चित्रं प्राप्यं मन्द विवारणं स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा चन्दनश्च शीतस्य शीतोमधुरश्च विविधस्य माल्यस्य धूमस्य विविधस्य च स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा उदामोहरता तत्र गन्धं विविधमदाह्वान् रसानां चन्दनानां च धूपानां चैव मूर्छितः स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा प्रभोः सुरभिगन्धो विमाने पुष्पे ददा श्यामां युता छत्राण्याः काचित् कृष्णा वराङ्गने स्व ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा काचित् काञ्चनवर्णाङ्ग्याः प्रमदा रट्टालये तासां द्रवशतु च वदनेन विमोचितं स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा पद्मिनीनां सुप्तीनां रूपमासीत् यदेभिः एवं सर्वशेषेण रावणान्तपुरकभिः ददर्श सुमहादिजा न ददर्श जानकीं स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा निरीक्षमाणा तथा श्रिया सा महाकवे जगामधीत्वा धर्मसाध्य सुसंगतः स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा परदारवृतश्च प्रसुप्त निरीक्षणं यदं कर्ममाचरितं धर्मलोपं करिष्यति स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा निहिमेवरधारणां दुष्टविषयवर्तिने इं च त्रिमया दुष्टः परदार परग्रहः स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः
हास कब्रे हिस कब्रे मुहुस कब्रे हिस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व तस्य प्रधानभुजन्तः पुनरन्या मनस्वनः निश्चिते कान्त निश्चितश्च कार्य निश्चयदर्शिने स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व कामं दुष्टा मया सर्वा विस्सा रावणस्त्रियः निमे मनसकृञ्जे विकृते उपजिते स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व मेनुयेत् सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभस्वा शुभस्वा सुदच्मे सुओं व्यवस्थितं स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व नान्यत्र मयि शक्या वैदाहि ब्रह्मार्गृतं श्रिया त्रिषु दुर्चिन्ते तदा सम्भ्रमार्गणे स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व यस्य तस्यां योनिः तस्यां दत्तमार्गणेन शक्त्या प्रवृत्तिनिष्ठा प्रगेश ब्रह्मार्गतं स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे मोहस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व तदिलम्बरतुतसभा शुद्धेन मनसा मया रावणान्त पुरस्सरं दृश्यते न च जानकी स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व देवकन्द्रकन्याश्च न कन्यश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यति जानकीं स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व तमस्यन् कवितत्रा वसिष्यान् वरस्त्रिया विक्रम्य तदा वीरः पज्जातु विचक्रमे स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व सा भूयस्वर श्रीमान् मारुत्नि अत्तमासुदः अपारभूनिं ओच्योतां विचक्रमे स्व ओमिच्चर्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दराखण्डे द्वादश सर्ग प्रारम्भः ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व सा तस्य मध्ये भवनस्य मारुतिः लतागृहान् चित्रगृहान् निशागृहान् जगामसितां परित्युदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनां स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व सा चिन्तयो मासः ततो महाकविः प्रियामस्यन् रघुनन्दनसितां ध्रुवं न सीता द्रिदे यथार्मे वचनवतो दर्शनमेधिमेधिरे स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व सा राक्षसान् परवरेण जानकी स्वशील संरक्षण तत्परासिदे नेनोदं प्रतुष्टकर्मणा अते भवेदारिपदे परे सदा स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व विरूपरूपा विकृता विवर्चिषो महारणा दीर्घ विरूपदर्शनः समीक्ष्य सा राक्षसराजयोषिता भयद्विनिष्ठा जनिके स्वरात्मजा स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व सीतामुद्वाष्टवनः वारुणं विवर्चकालं सहवानरेश्वरं न मे अस्य सिग्रीव सभीतिकादुदो बलवान् च वानरः स्वाहा ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व दुष्टान्तःपरं सर्वं तुष्टा रावणयोषितः न सीता दुरुषिते सद्वे वृथा जातो मम श्रमस्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व किन्मां वानराः सर्वे गतं वक्षन्तु संगताः गत्वे तत्रादयाविरं किं कृतं तत्वस्रः स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व दृष्टा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायवेष्यन्ति कालस्य यतिवर्तने स्व ओमागच्चागच्चायं निङ्ग्लें चामुण्डायै विचेरिं स ओम ऐं आं रां ह्रीं रों रैं रों रः हास कब्रे हिस कब्रे मुहुस कब्रे सह कब्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्व किं वा वक्षति वृद्धश्च यं वा अङ्गदश्च कदम्बारं समुद्रश्च वानरस्य समागताः स्व ओमागच्चागच्चायं निङ्ग्लें
चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः ओम सर्वकार्याणि शीघ्रं साधय साधय स्व अनिर्वेदो श्रियो मूलम् अनिर्वेदः परं सुखं भूय तत्र विचेषामि यत्र विचीकृतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स अनिर्वेदो सतं सर्वार्धेषु प्रवृत्तः करोति सफलं जन्तोः कर्म यत् करो तत् करो तेन सह स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तस्मात् निर्वेदकतुं चेष्टुम् अहमत्वम् अदृष्ट्यां च विशेषाणि देशान् रावणपालितान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स अपानशाला विचिता तदा पुष्पगृहाणि च चित्रशाला च विचिता भूयः क्रीडागृहाणि च स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्व निष्कुटान्तररज्या च विमानानि च सर्वसः इति सञ्च भूयो अपि विचेतुं विचक्रमे स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्व ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः सर्वकार्याणि शीघ्रं साधय साधय स भूमि गृहान् चित्रगृहान् गृहादि गुरुकान् उत्पतन् निपतन् च तिष्ठन् गच्छन् पुनः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स अपावृण् मञ्चधारणे कवटा अवघाटयन् प्रविशन् निपतन् च मे प्रतितन्नुत्तनभि स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स सर्वजगासञ्च विचारमहाकवि चित्रङ्गलमातृभिः नवकाशविचिते रावणान्तः पुरे तस्मिन् यं कपि न जगाम सह स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं सह ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स प्रकारान्तरज्यश्च वेदिका चैत्रसंश्रियः दीर्घापुष्करणाश्च सर्वं तैरावलोकितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स रक्षसुविधाकारा विरूपा विकृता तथा दुष्टा हनुमता तत्र न तु सा जनकजनकात्मजा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं सह ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स रूपेण प्रभालोके वराविचित्रा स्त्रिया दुष्टा हनुमतत्र न तु रघुनन्दने स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स न कन्यावरारोह पूर्णचन्द्रनिभारणः दुष्टानुमतत्र न तु सीता सुभज्मा स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्व प्रमुच्यारक्षेन्द्रिणा नागकन्या बलद्रुताः दुष्टानुमतत्र न तत्र न सा जनकनन्दिनी स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय सा स्वपश्चा महाभोः पश्चान्वरस्त्रिया विश्रान्तमार्तवान् हनुमान् मुहूर्तात्मज स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स उद्योगं नरेन्द्रिणा फलवनं सागरश्च व्यर्थं विष्टालो चिन्ता पुनरुपागमत् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्व अवतीर्यमानश्च हनुमान् मारुतात्मजः चिन्तामुजिगामधः शोकपतियत्नः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम इच्छे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे त्रयोदश सर्ग प्रारम्भः ओम ऐं आं ह्रां ह्रीं रः हास कवरेम हिस कवरेम हुस कवरेम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स विमानतः संक्रम्य प्राकारमर्युधमः हनुमान् वेगमानसे यदा विद्युद्गणान्तरे स्व ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडाय विचेरिं सा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं हेस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा संपरिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीसीतां वचनः कपिः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं हेस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स भूयिष्ठं लोलितं रामस्य चरिता प्रियं नाहं पश्यामि विधिः सीतां सर्वाङ्ग शोभनां स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं हेस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स फलफलानि तदाकानि सरांसे सरित सदा नद्यो अनुपुनाद चातुर्गा सदरणि धरास्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स नद्यो अनुपुनादश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीं स्वा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स हे सम्पादनासिदा रावणस्य निवेशने आख्याता कृतराजेन न च पश्याम्यहं तामहं स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स किन्नु सिदाद् वैदिः वैदिली जनकात्मजा उपतिष्ठेति विसारावणं दुष्टचारणं स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स क्षिप्रमत्वं ये सीता माताय रक्षसः विद्युतारामणेन अन्तराबद्धा भवेत् स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स अथवा रिमाणायाः पादिसिद्धनिषेविधे मन्ये तामर्या हृदयं प्रेक्षसागरं स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स रावणश्चोरविगण पूजाभ्यां भेडतेन चादयामन् विशालक्षे जीवितं चुक्ता युधमार्यः स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स उपरि परमानुनं सागरं कर्मतु सदा विचेष्टमाना भूत्वा समुद्रे जनकात्मजा स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स हो क्षुद्रेण मानेन रक्षन्ति शीलमात्मनः बन्धु भक्षदासिता रावणेन तपस्विनी स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्व ओम अथवा राक्षेन्द्रश्च पत्नी वसिदेक्षणा दुष्टादुष्टभावे भक्षदा सा भविष्यति स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्व संपूर्ण चन्द्रप्रतिमं पद्मपत्र निवेशनं रामस्य जायते वक्तं पंचत्वं कुपणागदा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्व रामालक्ष्मणेत्यहम् अयोध्ये चेतुमिथिले विलप्य बहुविधिः निस्ते भविष्यति स्व ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्व अथवा नीतामन्ये रावणस्य निवेशने नूनं लाल्यपदेशिता पञ्जरस्य विसारकः स ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स जनकस्य सुदासिता रामपत्नी सुपत्नी कदा उत्पलवक्षासि रावणस्य वशं व्रजेतु स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स विनस्ता वा प्रणस्ता वा मृता वा जनकात्मजा रामस्य बलिभारिश्च नानिवेदितुं क्षमं स्वा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स निवेद्यमाने दोषः स्यात् दोषात् जनवेदिने कथं खलु कर्तव्यं विषमं मृदुवात्मे स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रों रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व अस्मिन् वेगं ते कार्ये प्राप्तकालं क्षमञ्च किं बिभेति मतिं भूयो मतं भूयो हनुमान् प्रविचारयेत् स ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व इति सीता बोधिष्ठाहं वानरेन्द्रपुरीमितः गविष्यामि पुरुषार्थो भविष्यति स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ममेदं लङ्घनं यद्धं सागरस्य भविष्यति प्रवेशस्य लङ्काया रक्षाणं च दर्शनं स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व किं वा वक्षसि गिरिवो हर्यो वा समागतः किष्किन्धासु प्राप्तो तु वा दशरथात्मजो स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व गत्वादिकाकुच्चं वक्ष्यामि परमप्रियं न दुष्टेति मया सिदा ततश्चाजीवितं स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व पुरुषं धारणं कुर्वन्नं तेष्ण इन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं सुत्वा सा न भविष्यति स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं महेस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व त्वन्तु कूर्चगतं दृष्ट्वा पञ्चतगतवान् सम्प्रसान्तो मेधावी न भविष्यति लक्ष्मणः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व विनष्टो भ्रातरो सुतो भरतो अपि मरिष्यति भरतं च भर्तुं दुष्टा शत्रुघ्नो न भविष्यति स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व पुत्रान् मृतान् समीक्षादा न भविष्यन्ति मातुरः कौसल्या च सुमित्रा च कैकेयी च न संशयः स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व कृतज्ञस्य छन्दश्च सुग्रीवः प्लवगादिभः रामः तदा रामं तदा गतं दृष्ट्वा सच्चिज्यावधीयुतं स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व दुर्मणां गीतादीना निरानन्दा तपस्विनी पीडिता वर्षिकिना रुमा शुचिजीवितं स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व वालजेन दुःखेन पीडिता शोकर्षिता पश्यत्वस्य गते रज्ञे तारा अपि न भविष्यति स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व मातापितृविनाशेन सुग्रीवस्त्रेण सह कुमारपि जगतं स्व धारिष्यादि जीवितं स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व भर्तृजेन दुःखेन भूतानो सह श्रीराम च नष्टन्ति तले विष्णुमिरे विच स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व शान्तेन प्रदानेन मानेन च यशस्विना ललिताभिराजेन प्रणां शिक्षन्ति मानराः स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुष्ठन्ति समेत्य कपिकुञ्जरः स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व समुद्रः दाराः समेत्य भारतयस्त्रपीडितः शैलाग्रेभ्यः प्रतिष्ठन्ति समेषु विषमेष्य स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व विश्वबन्धुधर्मपि प्रवेशं जलनस्य वा उवास वधो सहस्रं प्रचरन्ति वानराः स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मौस्कव्रीं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व घोरमारोदुर्मन्ये गते मयि भविष्यति किश्वाकुलनाशस्य वनोकृशां स्व ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों रः
हास कवरिम हीस कवरिम हूस कवरिम होस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय सोऽहं नैव गमिष्यामि किष्किन्धा नगरीमितः न च शक्ष्यामि अहं दुष्टं सुग्रीवं मैथिली विना स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम होस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम अयगच्छास्ते धर्मात्मानो महारथो आस्यतो धरिष्यते वानरस्य मानस्पुनः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मोकाधारो नीतो वृक्षमूलिकावन प्रस्तोभिष्यामि वृद्धिश्चोजनकात्मजां स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सागरोन्मुचिदिशे बहुमूलबलादिके चिन्ता कृत्वा समीपे प्रविश्यामि समुद्रवर्णी सुधं स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स उपविष्टावस्यं या शङ्गनं स्याधिष्ठितः शरीरमर्चित्यान्ति वयसा सुपदानि च स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति महर्षि दृष्टं निर्याणमुद्वेवदेः संजिगापः परेच्छामि नेचत् पश्चामि जानकीं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुजातमाला सुभगा कीर्तमाला स्नेहभग्नं चररात्रियम् अवसिदावस्यद स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तपसो वा भविष्यामि नीतो वृक्षमूलिकाः नेतसः प्रतिगच्छामि तां दृष्टा सिद्धेष्टां स ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम इति प्रतिगच्छामि सीतामृतिकं यदा मङ्गले सिद्धे सर्वे वानरेण भविष्यति स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विनाशो भुवो दोषो जीवान् भद्राणि पश्यते तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवत संगमः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं बहुविधा दुःखा परसाधार्यान् मोहो नद्य चिदम्बरं शोकस्य कविकुञ्जरः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततो विक्रमसाध्या धैर्यवान् कविकुञ्जरः रावणं भावयिष्यामि तस्य क्रियं महाबलं कामस्तुर्दासूर्णं प्रत्याचूर्णं भविष्यति स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तवेनं सुप्रक्षिप्य उपरिसागरं रोमो योपरिष्यामि पशुं वसुधैर्वः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति चिन्तां समापन्नः सीतामृतिकं यदा ज्ञानशोकभरितात्मा चिन्तयामास वानरः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवसितान् अवश्यैः पश्यामि रामपत्नी सस्वनि तावदेतां पुरीलङ्का विचुनं पुनः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सम्पादिवसनं चापि रामं या ध्यानयामि हम अपश्यन् राघवो भार्यं निर्देहते सर्ववानरान् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अशोकवनकाजयं दुरीते महाध्रुवा हिमादिगमिष्यामि नाहि मुचितां या स्व ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम ऐं आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अशोकवनकाजयं दुरीये महात्मा हिमादिगमिष्यामि नाहि मुचितां या स्वाहा
ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डा एवि चेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वावसूम् आदित्यो रुद्र अश्विनो रुद्रा सदा आदित्यो अश्विनो मृतुभिजा नमस्कृत्य गमिष्यामि रक्षसां शोकवर्धनः स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाजित्वा तुराक्षान् सर्वा इष्ट्वा कुलनन्दिनीं सम्प्रदायस्य रामाय यदासितुं तपस्विनी स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा मूर्तुजत्वा चिन्तावकृतेन्द्रियावतिष्ठ महादुजा हनुमान् मारुतात्मज स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्मै जनकात्मजाय नमोस्तु रुद्रेन्द्रियेभ्यो नमोश्चन्द्रार्कमरुद्गणेभ्यः स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वादेभ्यः नमस्कृत्य सुग्रीवाय समर्धय सर्वा समालोक्य अशोकवनिकां प्रदेश स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वागतामरसापुरम् अशोकवनिकाशुभाम् उत्तरां चिन्तयामसा वानरो मारुतात्मजं स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय द्रवन्तु लक्ष्मणो भविष्यद्वनाकुला अशोकवनिकासिञ्च सर्वसंस्कार संस्कृता स्वः ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय रक्षणात् त्रिविधा नूनं रक्षन्ते भगवान् भगवान् सर्वात्मा नातिशोभं प्रभाद्वे स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय संक्षिप्तो मयात्मजा रामार्थे रावणश्च सिद्धिं मे संविधास्यन्ते देवर्षि गणः स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं सः ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय ब्रह्म स्वयं भगवान् देवस्य दिशन्तु मे सिद्धिमग्नस्य वायुश्च पुरुहूतस्य वज्रभूतः स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हौस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय वरुणपासस्य सोमदित्यो तदेव च अश्विनो च महात्मनो मोरुत्व सर्वये एव च स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सिद्धिं सर्वाणि भूतानि भूतानां जेव्य प्रभुदास्यन्य मम जाचान्ये परिदृष्टावद्गोचरः स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय त्वदुन्न सपाण्डुरुदन्तमप्रणं शुचिस्युतं मदमलासुलोचनं दक्षे तदारिकदाधरं कदानमहं वरसन्नतारादिवतुलिदर्शनं स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय क्षुद्रेण पापि नृसंसकरुणा सुधारणालङ्कृतवेषधारणा बालाभूता विवलातपस्नि कदन्नु मे दुष्टपदे अजसा भवेतु स्वाचर्ये श्रीमद् रामायणे वाल्मीके आदिकाव्ये सुन्दराकाण्डे चतुर्दश स्वर्ग प्रारम्भः ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय ओम सा मुहूर्त्वा सा मुहूर्त्वे योज्यता वर्षाजधिगमिदाम् अवप्लुतो महातेजः प्रकारं तस्वे स्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वतु संमृष्टा सर्वाङ्गः प्रकारस्तु महाकविः पुष्पदाग्रान् वसन्तादो ददर्शि विधातृमान् स ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सालानोशोकाञ्च भव्याञ्च पुष्पदान् उद्दालकान् नागवृक्षान् चूतान् मुखान् विस्व ओम आगच्चागच्चाय ह्रीं क्लीं चामुण्डाय विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः
मम सर्वकार्याणि शीघ्रं साधय सदय अध प्रमण संचन्नान् लता शत समावृतान् जामुक्तिमनाराजः पुप्लवे वृक्षवाटिकां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा प्रविच्य विचित्रां तां विहागे विनातां राजिदे काञ्चने चिवा पादपै सर्वतोवृतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स विहाङ्गे मृङ्गसङ्गैश्च विचित्रां चित्रान् उदयादित्य संगासां ददर्श हनुमान् कविः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स वृतां नानाविधैः वृक्षैः पुष्पोपगफलोपगैः कोकिले मृगराजश्च मत्तैः नित्यनिषेयुतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वां मृगुष्टमृजे काले मृगवृक्षसमाकले मत्तवर्मणसङ्गुष्टाः नानाद्विजगणायुधं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स मार्गमाणवरारोह राजपुत्री मनन्दितां सुखप्रसप्तान् वेगान् बोधयामास वानरः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स उत्पद्यते द्विजगणैः पक्षासाल समावृताः अनेकवर्णाः विविधा विमुजो पुष्पवृक्षैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स पुष्पावकिरणं स्वे हनुमान् मारुतात्मजा सुखवनकावचेदा पुष्पयोगिनी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स ओम तिस्सर्वा प्रदावन्तं ऊर्षषडाङ्गतं कविं दुष्टा सर्वाणि भूतानि वसन्ति इति मे रे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स वृक्षेभ्यः पतते पुष्पे अवकीर्ण बुद्धिविदैः रराजमुषधा तत्र परमदे विभूषिता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स तरस्वरे तत्सर्वः तरसा प्रकमिताः कुसुमान् विचित्राणि कुसुरुजुकविना तदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा दूर्तायुपराजिताः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स अनुमताभिगवदा कम्पदास्तेन गोतमाः पुष्पपर्णफलान्युषो मम जो पुष्पसारणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं सह ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स विहङ्ग सङ्गैर्मैनास्के स्कन्दमात्र श्रियाद्रुमाः बहु राघवासरे मुहूर्तेन निर्ताः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स निर्धूतकेशी यवता यदा मूर्तितवर्णका निष्पेत शुभदन्तुष्टि न केदन्ते विशदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स तथा लाङ्गुलस्तञ्च चरणाब्जाञ्च मृता बभूव अशोकवनिका प्रभग्नवर्पाद्भा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय स महालतारधामानि यदमत्तरसागभिः यदा प्रवृषिञ्जश्च मेघजालानि मुहूर्तः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं होस् कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा तत्र मणिभूमिश्च राजिदीश मनोरमः तदा काञ्चनभूमिश्च ददर्श विचरन् कविः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं रः
हास कवरिम हीस कवरिम हूस कवरिम होस कवरिम सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वावपि विधाकाराः पूर्णाः परमवारणा महार्वे मणि सोपानैः उपन्ने तत तत स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स मुक्ता प्रबलसिताः स्वाटिकां दुर्गुट्टमाः काञ्चने स्तारजे क्षत्रे तैरजे उपसोविधाः स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स पोल्लपद्मवनाः चक्रवाकोपकुचिताः नाट्योरसंस्थाः हंसारसनाथाः स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स विधे प्रसङ्गैश्च विचित्रां चित्रकाराणां प्रसादे सुमतिश्च निर्मिते विश्वकर्मणः स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स कारणये कृतमे चापि सर्वतः सुमलं कृतं एकैचित् पादः तत्र पुष्पोपगफलोपगः स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स सचिताः सुविधाधिकाः सर्वे सौवर्णवेदिकाः लता प्रताने बहुभिः पर्णैः बहुविरावृतं स्वामागच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स काञ्चनी स्वामेका ददर सरयोधमः वृतां मया विश्ववेदिकां समदध स्वाहा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय सो अपस्य भूभागञ्च नागप्रश्रवणान् च सुवर्णवृक्षान् अपरान् ददर्श शिखसन्निभान् स्वा ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वादेशां द्रुमाणां प्रभया मेरोरिव दिवाकरः मन्युतो विरः काञ्चनोऽस्मिदवानरः ओम आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व ॐ तां काञ्चने तारागणे मारुतेन विजितां किङ्कणीसनिटूषां तुष्टा विस्मयमागमत स्व ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं होस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा पुष्पदाग्रां रुचिरां तरुणाङ्गरबलभां तामरुग्यमावोः सिंसुभां वर्णसमृतां स्वा ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं सह ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं होस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व इतो दृच्छां विधिः रामदर्शनलालसां यतुश्वेतसिद्धुकार्ता सम्पादितमिदृच्छा स्व ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्व चम्पकाचन्दने चैव राम्यं अशोकवनिकाजीं दृढं रम्या दुरात्मनः चम्पकाचन्दने चैव उक्लेशि भूषिता स्व ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स इं चलनीलं या द्विजसङ्गनिषेयुधा इमां सारमैष्ठ्यो नोनमेष्ठ्यति जानकी स्वाहा ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा रामा रागमोक्षे राघवस्य प्रियासिद्धि वनसञ्चारकुशला दुर्वमेष्यति जानकी स्वा ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाध्वामृतसावक्षि वनस्यासि विशिष्टां रमेष्यतचार्योः रामचिन्तानकरसिदा स्वाहा ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कफ्रः मम सर्वकार्याणि शीघ्रं साधय सदय सा रमसुखावसन्तता सा देवी वनमलोचना वनमसेरता नित्यैषि वनचारिणी स्वाहा ॐ आगच्चागच्चायं ह्रीं क्लीं चामुण्डायै विचेरिं स ॐ ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः
हास कवरीं हीस कवरीं हूस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वने चराणां सुतं नूनं श्रीदापरा रामश्चैदापर्या जनकसुधासिदे स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्व ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सञ्जिकालमनस्यव ध्रुवमेष्टि जानकी नदी चैवां शिवजलां सिन्ध्यार्थे वरवर्णे स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्याप्यान् रूपयम् अशोकवनिका शुभा शुभायापर्निवेदश्च पत्नी रामस्य समता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं हसः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति जीवत सा देवी तारावतिमनागमेश्च सोमच्च इमां शिवजलां नदीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं मत्वा मनुमान् महात्मा प्रतिष्ठमण्डो मर्जेन्द्रपत्निमवेक्षमाणस्य ददर्श सर्वं सुपुष्पिते पर्णगणे नीर्ण स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे पंचदश सर्ग प्रारम्भः ओम श्रों नमो ओम ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा वेक्षमाण तत्र मार्गमाणे स्मैद्रीम् अवेक्षमाणस्य महीं सर्वदा अन्वेक्षदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सन्तानकलधाभिश्च पादपै उपशोभितां दिव्यगन्धर्वशोभितां सर्वतः कृतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां सनन्दनसङ्कासां भोगभक्षविरावृतां हरिप्रसदसुमन्दां कोकिलाकुलनिस्फुरां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काञ्चनोत्तलोत्तमे वापि शोभितां बहुहासनगोपितां भूमि गृहायितां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सर्वर्तु कुसुमेरम्यां बलवती च पादपेः पुष्पदानमशोकना श्रिया सूर्योदये प्रमान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा परिदीप्तमिव तत्र स्वमारुति समुदेशदा निष्पत्र सैकाविहागे कुर्यमाणः विवास कुरुतु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विनिश्चद्भितत्सः चित्रे पुष्पापतंसके आमूल पुष्पनिचितैः अशोके शोकनासने स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुष्पभारतश्च सुसिद्धिरिमितिं कर्णिकारैः स्मृतेः किञ्चिकै सुपुष्पितैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा देशः प्रभयादिशां प्रदीप्ता विसर्वतः पुन्नागः सप्तवर्णं च चम्बकोद्दालकस्तदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विवृतमाला बाहुवः शोभन्ते स्मः सुपुष्पिताः शैतकुम्भनिभाः केचिदग्ने शिकोपमा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नीलाञ्जनिभाः केचित् तत्र शोकसहस्रशः नन्दनं विधोद्यानं चित्रं चैत्ररथं यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास कवरीं हीस कवरीं हूस कवरीं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अतिवृत्तिं वाचिन्यं दिव्यं तं याश्रियावृतं द्वितीयमुचाकाशं पुष्पद्दुर्गणायुधं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पुष्पर रत्नचितैः चित्रं स्पञ्चमं सागरं यथा सर्वर्थपुष्पेन चितं पादमे मुदगन्धभिः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा नाना निनादैरुद्यानं रम्यं मृगणयेत् विजयेः अनेक गन्धर्ववाहं पुण्यगन्ध मनोरमं शैलेन्द्रविन्दाज्यं द्वितीयं गन्धमातरं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अशोकवनिकायां तु दस्यां वानरवङ्गवः सा तदर्था विदूरस्था चैत्रप्रसादमुचितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा मम सर्वकार्याणि शीघ्रं साधय स्वाहा मध्ये समशास्त्रिणा शितं कैलासवर्णनं प्रबालकुरुतसाकारं दप्तगांजर्वेदिकीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पुष्णन्ति चाकुञ्चे ज्योतिमानवश्रिया विमलं ब्राह्मसुभवत्तौलिकन्दिवाम्बरं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततो मलनसंविदं राष्ट्रां समावृतां स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा उपवासगुरुसादेन निःश्वसन्ति पुनः पुनः तत्र शुक्लपक्षादो चन्द्ररेखां विवामलं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा मन्दं प्रज्ञायमानेन रूपेण रुचिरप्रभां वेनद्धां देवशालेन शिखां विभावसो स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पीतेनेकेन संहिता कृष्णोत्तम वा सा समं कामलङ्कार विभुतामधिनीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा व्रीणितां तुक्सम्पन्नानां परमलानि नवस्त्रीं ग्रहाणं गार्केनैव मेवितां विरोणिं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अश्रुपूर्णमुखीदीनां कुरुसामानसरेण च शोकध्यानपराधीनां नित्यं दुःखपरायणां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा प्रियं जन पश्यन्ति राष्ट्रीयगणं सगणेन मगीहिणा सगणां हतामि वा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं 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 सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा नीलनागभयाविन्या जङ्गनं गदयेकया नीलया नीरदापाये वनराज्यमिहेमि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सुकार्वां दुःखसम्पन्ना व्यसनानुकोविदां तां समीक्ष्य विशालक्षि अधिकं मलिनाङ्कुशां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ह्रीमाण तदादेन राक्षसा कामरूपिणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा यदा रूपाः दुस्ताहे तदा रूपे वङ्गना पूर्णचन्द्रान्ना शुभ्रं चारुत्रव्योधरां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा कुर्वन्तीं प्रव्यादेवी सर्वा विधिमिरादिशः तां नीलकोशीं विमोष्टिं सुमज्जां सुप्रतिष्ठितां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सीताम्बरसाक्षी मानवदस्य रतिं यथा इष्टां सर्वजगतः पूर्णचन्द्रप्रभां विव स्वाहा
ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास् कवरीं हीस् कवरीं हूस् कवरीं हौस् कवरीं सः कवरः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा भवो सुद्रमासीनां नीतावतांसीं निःश्वास बलां वीरं विजिगेन्द्र स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विचेरिं